हरे श्री सप्तश्लोकी ॐ अष्ट श्री दुर्गाशब्दश्लोकी सोस्त्रमहामन्त्रस्य नारायणो ऋषिः अनुष्टुप्दीनि चन्तांसि श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवताः श्रीजगतां प्रीत्यर्थे पा पाडे विनियोगः ओम्यानि नामभिचेतांसि देवी हिसा, सा पलाताकृष्य मोहाय महामाया प्रयच्छति दुर्गे स्मृता हरसि बीदिमशेषजन्तोः स्वस्थै स्मृता मतिमतीव शुपां ततसि दारित्र्यदुर्गभयहारिणि कात्वदन्या, सर्वोपकारकरणाय शदार्थचित्ता शर्वमङ्गलमाङ्गल्ये शिवे शर्वार्थजातिके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तु ते शरणाकत दीनार्त परित्राणापरायणे हरे देवी नारायणि नमोस्तु ते सर्वस्वरूपे सर्वे सर्वशक्ति समन्विते भयेभ्यस्त्रागिनो देवि दुर्गा देवी नमोऽस्तु ते रुकान शेषानसि दुष्टा रुष्टा दु कामान् सकला न त्वामाश्रितानां न पि त्वामाश्रिता ह्याश्रयतां प्रया பிரசமனம் பாராயணம் பக்தியுடன் படிப்பவர்கள் துக்கம் விரோதம் நீங்க வீடு நிலம் செல்வம் முதலிய எல்லா நலன்களையும் ஸ்ரீ துர்கையின் அருளால் அடைவார்கள் श्री महिषाश्रुडम् अर्दिनि सूत्र ऐ गिरिनन्दिनि नन्दित नंदी मेदिनि विश्व नुते गिरिवरविन्द्यसिरोदिनिवासिनि विष्णुविलासिनि जैष्णुनुते भगवदिगे कन्दकुडुम्बिनि भूरि कुडुम्बिनि भूरिकृते जय जय गे शाशुरमार्दिनि रम्यकवर्तिनि शैलशुते शुरवरवर्षिणि दुर्धरदर्षिणि दुर्मुगमर्षिन् हर्षरते त्रिपुवनपोषिणि शङ्कर दोषिणि गिल्पिशमोषिणि को शरते कनुजनिरोषिणि तिधिषुधरोषिणि दुर्मदसोषिन् सिन्धुसुते जय जय हे शैलशुते लाप्रियवासिनि हासरते सिकरि सिरो Gobनि तोंगकी मालय शुणगनि चालै मद्यक ते मधु मधुरे मधु कैटप कञ्चिनि कैटप पंचिनि रासरते जय जय के मगि शाशूर मर्धिन रण्यक बार्थिनि शैलशुते आईचद कंटवि कंटि दरुण्ट विदु ण्ड गजाधिपते रिपु गज कण्डवि तार चण्ड पराक्रम चण्ड मृगाधिपते निज भुज तण्ड निपादित कण्ड निबादितमुण्ड पदाधिपते जय जय